ॐ श्रीनारदोवाच प्रणम्य देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षम् गजभक्तं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटनीव च सप्तमं विज्ञराजं च धूम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसंहम्य पटेन्नरः न च विज्ञभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्दिलभते विद्यां धनार्दिलभते धनं पुत्रार्दिलभते पुत्रान् मोक्षार्दिलभते गतिं जपेद्गणपतिस्तोत्रम् षड्भिर्मासैफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा य समर्पयेत् तस्य विद्या भवेत्सर्व गणेशस्य प्रसादतः इति श्रीसङ्कटनाशनगणेशस्तोत्रं सम्पूर्णम्